सुप्रभात मित्राणि नमः संस्कृताय स्वागतमस्ति भवतां भवतीनां च सरल संस्कृत संभाषण यूट्यूब दृश्य मित्राणि साम्प्रतं वार्ताः श्रूयन्ताम्। विश्व संस्कृत सम्मेलनं पुरी क्षेत्रं लोक भाषा प्रचार समिति अस्य मासस्य अन्तिम सप्ताहे गुवाहाटी नगरे विश्व संस्कृत सम्मेलनम् आयोजयिष्यति। अस्मिन् सम्मेलने विश्वस्तरीयाः गोष्ठ्यः प्रचलिष्यन्ति। गोष्ठीषु आध्यात्मिक क्षेत्राय संस्कृतस्य योगदानं, सांस्कृतिक लोकाय संस्कृतस्य उपायनं, जागतिक विज्ञान क्षेत्राय संस्कृतस्य प्रदेयानि, विश्व साहित्याय संस्कृतस्य योगदानं, विश्व भाषाभ्यः संस्कृतस्य उपायनम् इति आदिषु विषयेषु प्रबन्ध मण्डनानि भविष्यन्ति। विश्व संस्कृत सम्मेलन विषये अधिक ज्ञानार्थं दत्तदूरवाणीनां सम्पर्कं कुर्युः इति संयोजकाः सूचयन्ति। अग्रे सरामः श्रोतारः। युद्ध नौकाये प्रथमतया महिलाधिकारिणी नवदेहली इदं प्रथमतया भारतीय नौकादलस्य युद्ध नौकाये महिला अधिकारिण्याः नियुक्तिः कृता अस्ति। महिलानामपि सैन्ये समान अवकाशस्य प्रदाने निर्धारणम् एतत् स्वीकृतम् इति नौकादलस्य मुख्यस्थः अड्मिरल् आर् हरेश कुमारो वदत्। परमाधिकारिण्याः नामधेयं न प्राकटयत्। नौकादलस्य दिनाचरणात् पूर्वं पत्रिकागोष्ठ्यां भाषमाणः सः इदं प्रथमतया महिलामेकां कमाण्डिंग अधिकारिणीं कृतवन्तः इति अकथयत्। कमाण्डिंग अधिकारिणीं कृतवन्तः इति अकथयत्। श्रोतारः अग्रे सरामः। आरोग्य योजना आरब्धा। वयनाडु अग्रिमे वत्सरे लोकसभा निर्वाचन भविता। अग्रिमे वत्सरे लोकसभा निर्वाचनं भविता। तत्र यदि कांग्रेस पक्ष अधिकारं लप्स्यते तर्हि राजस्थान राज्ये यादृशी आरोग्य योजना अनुष्ठापिता अस्ति तादृशेव भारतम् आरप्स्यते इति पक्षस्य नायकः राहुल गान्धी आश्वासनम् अदत्। सः अधुना स्वक्षेत्रे केरलराज्यस्य वयनाडु नगरे वर्तते। सः राजस्थान राज्ये निर्धनकल्याणाय आरब्धम् आरोग्य योजनां प्राशंसत्। सुल्तान बतेरी प्रदेशे नूतनतया निर्मितं स्वायत्त रुग्णालयम् उद्घाट्य सः अभाषत। सः वाचम् अनुवर्तयन् उत्तमारोग्यसेवायाः प्राप्तिः जनानां मूलभूतः अधिकारः। अतः निर्धनेभ्यः न्यूनधने आरोग्यसेवां दातुं केन्द्रसर्वकारः बद्धो वर्तते। एतद्दिशि राष्ट्रियस्तरे आरोग्यरक्षणविषये पुनर्विमर्शकरणस्य आवश्यकता विद्यते। राजस्थाने चिरञ्जीवी आरोग्य योजना आदेशे आदर्शभूता अस्ति। 50 लाख रूप्यकाणां धनरक्षणं तया योजनया दर्श्यते। अतः तत्र निर्धनाः अशक्ताः च आतङ्करहिता इति अवोचत्। श्रोतारः अग्रे सरामः। वर्षे 21 लाख जनानां बलेः नवदेहली विश्वे एव अत्यन्तं प्रदूषितं वायुगुणस्तरं प्राप्तवती नगरी। नाम राष्ट्रस्य राजधानी नवदेहली। सर्वरीत्या बाह्य वातावरणस्य वायुमालिन्यं भारते प्रतिवर्षं 21.8 इति लक्ष जनानां मृतये कारणं वर्तते इति आतङ्कारक विषयः प्रकाशतां गतः। वायुमालिन्येन अधिक मरणसम्भवेषु राष्ट्रेषु चीनाया अनन्तरं चीनाया अर्थात 24.4 इति लक्षं नन्तरस्थानं भारतस्य अनन्तरम् अस्ति भारतस्य। एवं विश्वस्य पुरातनेषु वैद्यकीयपत्रेषु अन्यतमेन ब्रिटेन मूलस्य बीएमजे प्रकटितम् अध्ययनवृत्तं सूचयति। एतेन सहैव निर्माणोद्यमः, विद्युतः उत्पादन, परिवहने फासिल ईंधन उपयोगेन जायमानं वायुमालिन्यम् आविश्वम् 51 लक्षम् अधिक मरणाय
कारणं भवतु वर्तते। एतद् नवदशोत्तरद्विसहस्रतमे वर्षे विश्वे सर्वरीत्या बाह्यङ्गन वायुमालिन्य सञ्जातानां 83 लक्षस्य मरणप्रमाणस्य 61% अंशेन समानः इति वृत्तं सूचयति। श्रोतारः अग्रे सरामः। न्यूयॉर्क मध्ये भवन ध्वंसः, लखनऊ अपराध प्रकरणेषु भागे निर्मितानि अक्रम भवनानि बुलडोजर उपयुज्य रिक्तीक्रियमाणानि वर्तन्ते। बुलडोजर बाबा इत्येव ख्यातस्य योगी आदित्यनाथ वर्यस्य उत्तरप्रदेश सर्वकारः इदानीं न्यूयॉर्क इत्याख्ये स्थलेऽपि एतत् तन्त्रम् उपायुक्तं, परम् एतत् न न्यूयॉर्क नगरम्। उत्तरप्रदेशस्य राजधान्याः लखनऊ नगर्याः बाह्यवलये न्यायनियम विरुद्धं निर्मीयमाणं न्यूयॉर्क सिटी इति आख्यं विस्तरणं मंडल प्रशासनं बुलडोजर यन्त्रेण सह नगरपालिकायाः कर्मकराः ध्वंसम् अकुर्वन्। श्रोतारः अग्रे सरामः। पाकिस्तान बांग्लादेशिनोः बन्धनं हजारीबाग। इतोपि वर्षद्वये एव पाकिस्तान बांग्लादेशयोः सीमप्रदेशे क्रियमाणं तन्त्रीसंयोजनकार्यं समापयिष्यते इति केन्द्रगृहसचिव अमित शाह सूचयत्। सीमभद्रतादलस्य स्थापनादिनाचरणे भाषमाणः पाकिस्तान बांग्लादेशयोः मध्ये तन्त्रीबन्धनकार्याय इतोपि 60 किलोमीटर अवशिष्टम्। एतद् वर्षद्वये समापयिष्यते। तन्त्रीबन्धने अशक्ये स्थले लेसर तन्त्रज्ञानम् उपयुज्य मानव उच्चार्य प्रेषणस्य उपरि नियन्त्रणं मानव चौर्य प्रेषणस्य उपरि नियन्त्रणं स्थाप्यते इति अकथयत्। श्रोतारः अग्रे सरामः। सूर्याध्ययनाय उड्डायितादित्येन कार्यारम्भः नवदेहली। सूर्यस्य अध्ययनाय उड्डायित महत्वाकांक्षिणी आदित्य एल प्रथम नौका शनिवासरे सौरमारुतानाम् अवलोकन कार्यम् आरभत। उपग्रहे आदित्य सौरकण प्रयोगे पेलोड स्वकार्यं सहजतया निर्वहत् अस्ति इति बाह्याकाश संशोधनालय संस्था असूचयत्। भूमेः प्रभावलयात् बहिः गतवती आदित्य एल प्रथम बाह्याकाशे 9.2 लक्ष किलोमीटर प्रयातुं साधनद्वयं सम्प्राप्तम्। श्रोतारः अग्रे सरामः। अष्टपुत्र सौभाग्यवती भव। मास्को देशस्य जनसंख्यां वर्धयितुं रष्या देशस्य प्रत्येकं विवाहिता महिला कनिष्ठम् 8 पुत्रान् प्राप्नुयात् इति रष्या अध्यक्ष व्लादिमीर् पुटिनः स्वदेशस्य महिलाभ्यः आकारणं प्रादात्। मास्को नगरे विश्व रशियन नागरिक सभाम् उद्दिश्य भाषमाणः पुटिनः अग्रिमेषु दशकेषु अग्रिमसन्तत्यै रष्या देशस्य जनसंख्यायाः संरक्षणं वर्धनं च अस्माकं लक्ष्यम् इति अवोचत्। अस्माकं नैके जनाङ्गीयगणाः 4-5 इतोपि अधिकान् पुत्रान् प्राप्य बृहत् कुटुम्ब प्राप्ते सम्प्रदाय आरक्षन्। अस्माकं माता मह्यः पिता मह्यादयः 7-इतोपि अधिकपुत्रान् प्राप्नुवन्। वयमेतत् सम्प्रदायं रक्षेम। प्रत्येकं विवाहिताः महिला कनिष्ठरूपेण 8 पुत्रेभ्यः जन्म प्रदद्यात् इति अकथयत्। श्रोतारः अग्रे सरामः। वित्तकोशे 18 कोटि लुण्ठनम्। इम्फाल मणिपुर प्रान्तस्य उख्रुल मण्डलस्य वित्तकोशम् आक्रम्य लुण्ठनं कृतवन्तौ 18.8 इति अर्थात 18 कोट्यधिक रूप्यकाणि अचोरयन् इति घटना अघटि। कर्मकरे गुरुवासरे कार्यं समाप्य वर्तमानेषु अकस्मात् शस्त्रास्त्र सहित 19 जनानां गणः कर्मकरान् भाययित्वा शौचालये संस्थाप्य तान् ततः 18.8 इति कोटि रूप्यकाणां लुण्ठनं कृत्वा पलायनम् अकरोत्। अक्रूल मंडलस्य वित्तकोशेभ्यः सर्वेभ्यः एटीएम केन्द्रेभ्यश्च प्रेषणसिद्धानां रूप्यकाणां लुण्ठनम् एतत्। मणिपुर राज्ये गतेभ्यः केभ्यश्चन मासेभ्यः पूर्वं जनाङ्गीय हिंसाचारस्य आरम्भानन्तरम् एतत् तृतीयं वित्तकोश लुण्ठनम् इति ज्ञायते।
श्रोतार अग्रे सरामः। पाम्बभायनं बेंगलुरु कर्णाटकस्य राजधान्याः बेंगलुरुनगर्याः बाह्यवलये विद्यमानेभ्यः प्रतिष्ठितेभ्यः सप्ततमे शालाभ्यः बाम्भायनस्य विद्युन्मान् पत्राणि आगतानि इति सहस्राधिका छात्रा पालकपोषकास्तः भयम् अन्वभवन्। बेंगलुरुनगरस्य 48 ग्रामान्तरमण्डलस्य 22 शालाभ्यः खैरिजेट्स् नाम्नि भायनस्य पत्राणि समागतानि। अनुक्षणं स्फोटक निष्क्रियदलम् आरक्षकाश्च आगत्य पर्यशीलयन् ततः मिथ्याभायन् पत्राणि इति ज्ञात्वा विद्यार्थिनः पालकपोषकाश्च निश्चिन्ता जनेषु भयसृष्टये एव विदेशेभ्यः पत्राणि आगतानि स्युः इति नगर आरक्षकायुक्तः बी दयानन्द असूचयत्। प्रकरणस्य अन्वेषणाय विशेष दलस्य रचना अकारि। श्रोतारः अग्रे सरामः। सर्वपक्षाणां सभा नवदेहली संसदो शैत्यकालीनस्य अधिवेशनस्य नेपथ्ये केन्द्रसर्वकारः शनिवासरे सर्वपक्षाणां सभाम् आकारयत्। संसदीय व्यवहार सचिवः प्रहलाद जोशी सभायाः नेतृत्वं निरवहत्। रक्षण सचिव राजनाथ सिंह वाणिज्य सचिव पीयूष गोयल संयोज्य ज्येष्ठ नायकाः सभायां भागिनो भवन्। सभायां संसदः सुगमकार्याय सर्वकारः विपक्षाणां सहकारं प्रार्थयत्। चतुर्थे दिनांके शैत्यकालीनस्य संसदोधिवेशनं प्रारभ्य 22 दिनांके समाप्तिम् एष्यति। आहत्य 15 दिनानि यावत् संसत्कलापः प्रचलिष्यति। श्रोतारः अग्रे सरामः। जनसमीपे 2000 मुंबई व्यवहारात् प्रति स्वीकृतानि 2000 रूप्यकाणि इतोपि जनतायाः समीपे वर्तन्ते। तावता जनैः 97% अर्थात् 3.650 लक्ष कोटि रूप्यकाणि प्रत्य आगतानि। इतोपि जनानां समीपे 6.97 कोटि रूप्यक मूल्ययुतानि 2000 रूप्यक पत्राणि वर्तन्ते इति रिजर्व वित्तकोषो सूचयत्। 23 वर्षस्य मे मासस्य 19 दिनांके रूप्यकं 2000 प्रति स्वीकृतानि आसन्। श्रोतारः अग्रे सरामः। कोट्यधिपति बालकः मुंबई कौन बनेगा करोड़पति, कः कोट्यधिपति भविष्यति इत्याख्ये दूरदर्शन कार्यक्रमे 14 वर्षीय मयांक विजयं प्राप्य कोट्यधिपति अभवत्। कोटि रूप्यक विजेता अत्यन्तं कनीयान् बालकोऽयम्। अमिताभ बच्चनेन क्रियमाणस्य कार्यक्रमस्य 15 कार्यक्रमे हरियाणा प्रान्तस्य महेन्द्रगढ़ नगरस्य 8म कक्षा छात्र मयांकः 16 वृत्तेषु सर्वत्र समीचीनानि उत्तराणि प्रादात्। 7 कोटि रूप्यकाणां प्रशस्तेः 17तम प्रश्नात् दूरे गतवान् इति तानि प्राप्तुम् एषः असमर्थो समजायत। श्रोतारः अग्रे सरामः। शीतकाले गुडस्य उपयोगः आरोग्यवर्धकः। शीतकाले देह उष्णत्वेन रक्षितव्यः, तेन सह आरोग्यविषये अवधानं स्थापयितव्यम्। तेन सह अवधानं स्थापितव्यं। स्वीकृत आहारः देहारोग्यं रक्षितुं महत्वपूर्णं पात्रं वक्ष्यते। तदा शीतकाले कः आहारः स्वीकारार्हः गुडं को नेच्छति? सर्वेषां गुडः आरोग्यदृष्ट्या अत्युत्तमः। शीतकाले गुडसेवनेन बहवः लाभाः सन्ति। गुडः उष्णाहार पदार्थ इति गण्यते। शीतकाले आम्लेन सह गुडसेवनम् आरोग्यवृद्धये उत्तमम्। एतयोः मधुराम्ल रुचिः रोगनिरोधकशक्तिं वर्धयति। शीतकाले गुडचहायां तुलसीपर्णस्य उपयोगेन रक्तशुद्ध्या सह रक्तकणानां वर्धनं भवति, प्रत्युर्जतां निवारयति। शीतकाले जीर्णक्रिया समस्या अधिका वर्तते। एतां दूरीकर्तुं घृतेन सह गुडस्य सेवनम् उत्तमौषधम्। मलबद्धतां निवारयति। रात्रिसमये क्षीरं गुडं हरिद्राचूर्णमिश्रस्य पानेन उदरस्य तापशोथः न्यूनः भवति।
श्वासोच्छ्वास शीतबाधा न्यूना भवति यदि चिकित्सकस्य मार्गदर्शनेन नियमपालनेन आयुर्वेदोक्तेन सम्यक् आहार सेवनेन शरीरारोग्यं दृढं भवति। श्रोतार अग्रे संस्कृतं नाम जीवद्भाषा। संस्कृत निर्माणे शब्दानुसारिणी व्यवस्था दरीदृश्यते सा तु लोकतः सिद्धा व्याकरणेन अनुव्याख्याता च। अस्मिन् विषये पाणिनि प्रणीतानि कतिपय सूत्राणि द्रष्टव्यानि। अंतरान्तरेण इति शब्दद्वययोगे द्वितीया विधानं स्प्रियः दीक्षितः इति सूत्रेण स्प्रियते प्रयोगे इष्टस्य संप्रदानसंज्ञा विधानं च अत्र उदाहरणत्वेन स्वीकर्तुं शक्यते। अंतरा इति आकारान्तम् अव्ययम् अंतरेण इति अपि अव्ययं शाब्दिं व्यवस्थां स्मारयति। स्प्रियते सर्वे लकाराः इष्यन्ते स्प्रियालुः स्प्रयालुः इति विशेषणम् अपि अत्र इष्टस्य संप्रदानत्वे ततश्चतुर्थी विधाने च उदाहरणं भवति। यथा भोगेभ्यः स्प्रिययालौ न हि वयं भर्तृहरेः शतकत्रयम्। कालिदासः तु स्प्रियालोः प्रयोगे सप्तमीं विहितवान् इति पश्यामः। यथा तपोवनेषु स्पृहयालुः एव। भट्टोजी दीक्षित मते स्पृहैरीप्सितः इति सूत्रेण ईप्सित मात्रे संप्रदान संज्ञा। प्रकर्ष विवक्षायान्तु परत्वात् कर्म संज्ञा। पुष्पाणि स्पृहयति हेलाराजमते तु स्पृहयति योगे संप्रदानमेव। अतः पुष्पाणि स्पृहयति पुष्पाणां स्पृहयति इति असाध्य एव असाध्येव। श्रोतार अग्रे सरा। जीव गोस्वामी विद्वान डॉक्टर एच.वी. नागराज राव वंग देशस्य श्रेष्ठेषु विद्वत्सु कविषु भक्तेषु च अग्रगण्यः। जीव गोस्वामी अयं महानुभाव रूप गोस्वामिनः शिष्यः। चैतन्य महाप्रभोः प्रभावेण श्रीकृष्ण भक्ति प्रवहति स्म वंगदेशे। तस्या हरिभक्तेः प्रसाराय जीव गोस्वामिना समस्तं सर्वस्वं निवेदितम्। जीव गोस्वामी 16 शतमाने जीवति स्म। तस्य जीवनकालः 97 वर्षाणि इति श्रूयते। रामकेली नाम्नि ग्रामे तस्य जन्म अभवत्। रूप सनातन गोस्वामिनोः कनीयान् भ्राता अनुपमः जीव गोस्वामिनः पिता। तस्य शैशव एव अनुपमो मृतः। तथापि जीव गोस्वामी विद्याभ्यासं सततं कृत्वा वंगभाषायां संस्कृत भाषायां च अपार विद्वत्त्वं लेभे। नवद्वीपे तस्य अध्ययनं प्राचलत्। ततस्तेन विष्णुभक्ति प्रचाराय जीवनं समर्पितम्। वृंदावन क्षेत्रं गत्वा स तपस्ते ग्रन्थांश्च बहून् रचयामास। मोघल चक्रवर्ती अक्बरोऽपि तस्य दर्शनं लब्धवान् इति वदन्ति। जीव गोस्वामिना रचितानां ग्रन्थानां परिमिताः 18 पुराणपरिमितेः अधिका आसीत्। तेन हरिनामामृत व्याकरणं च निर्मितं यस्मिन् संज्ञाः सर्वाः हरिनामरूपाः सन्ति। तत्र स्वराः सर्वेश्वराः कथ्यन्ते व्यञ्जनानि विष्णुजनाः इति च। ह्रस्व इति अस्य स्थाने वामन इति दीर्घ इत्यस्य च त्रिविक्रम इति संज्ञा। एवं इतराः संज्ञाः अस्य संस्कृत व्याकरणस्य सूत्राणां पठनेन हरिनाम संकीर्तन पुण्यमपि लभ्यते। धन्यो जीव गोस्वामी यः सर्वान् मनुष्यान् हरिभक्तान् अचिकीर्षत्। श्रोतार अग्रे सरामः। हस्ताक्षराभियानम् आरब्धं। देहली अद्यारभ्य 20 दिनाङ्कपर्यन्तम् आम आदमी पक्षस्य नेतारः मुख्यमन्त्रिणा अरविन्द केजरीवालेन सह प्रत्येकमपि जनस्य गृहं गत्वा वार्तालापं करिष्यन्ति। तत्र आम आदमी पक्षस्य परिषदाः पदाधिकारिणः अपि भागं वक्ष्यन्ति। जनैः सह चर्चां कृत्वा तेषाम् अभिप्रायं सङ्ग्रहीष्यन्ति। अमुं विचारं पक्षस्य राज्यसभा सदस्य राघव चड्डा प्रदेश संयोजक गोपाल रायश्च गुरुवासरे
वार्तागोष्ठ्याम् अकथयताम् प्रायः वदन् अस्माकं पक्षः देहल्याम् अद्भुतं कार्यं निर्वहन् वर्तते। अस्मत् कार्यम् अवलोक्य भारतीय जनता पक्षस्य ज्येष्ठनायकाः देहल्यां कदापि तत्पक्षाधिकारं नैव लप्स्यते इति आतङ्किताः सन्ति। अत एव वाममार्गेण केज्रीवालम् अवरोद्धुं ते प्रयत्नरताः। मद्यपानप्रकरणं निमित्तीकृत्य अस्मत्पक्षस्य नायकाः मनीष सिसोदियादयः कारागारं मोघं प्रेषिताः। अधुना मुख्यमन्त्रिणा बन्धनाय षड्यन्त्रं संरच्यमानमस्ति। भारतीय जनता पक्षः अस्माकं श्रेयः न सहते। सम्प्रति प्रतिगृहं गत्वा तेभ्यः पत्रं प्रदास्यते। पत्रे वर्तमानानां विषये चर्चां जनाः कर्तुम् आरभन्ते। तेन जनाः अस्माभिः सह वर्तन्ते इति अंशविरोधिभिः ज्ञायते इति अवदत्। श्रोतारः अग्रे श्रामः अद्यतनीया वार्ता अत्रैव समापयामि। मिलामः पुनः अभिनववार्ताभिः सह। श्वः तावत् मङ्गलं भवतु। जयतु संस्कृतं जयतु भारतम्। यदि भवन्तः सर्ववृत्तान्तं यदि ध्यानेन पठन्ति तर्हि सर्वत्रापि प्रेषयन्तु। पुनः लाइक अवश्यमेव कुर्वन्तु। अन्यैः सह इतोपि प्रेषणं कुर्वन्तु। नमो नमः। जयतु संस्कृतं जयतु।